स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोद्धाः पयश्वतीः प्रदिशः सन्तु मदीयम् विष्णोरराटमसि विष्णोः शानपत्रेस्तो विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णु वेत्वा अग्निर्देवता वातु देवता सूर्यो देवता चन्द्रमा देवता पशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता द्यौः शान्तिरन्तुनः समुद्रजा मङ्गलं दिशतु नो महेश्वरे मङ्गलं दिशतु नः सरस्वती मङ्गलं भगवान् शम्भो मङ्गलं वृषभध्वजा मङ्गलं पार्वतीनाथ मङ्गलाय तनोहर मङ्गलं भगवती देवी मङ्गलं सिंहवाहिनी मङ्गलं सिद्धिदात्री च मङ्गलाय नमो नमः हरिः ओम् चन्द्रमा मनसो जातचक्षुः शौर्यो